ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिं आधारं सर्वविद्यानां हयग्रीवं उपास्महे। इकारान्तः पुल्लिङ्गः पतिशब्दः प्रथमा विभक्तिः पतिः पति पतयः। द्वितीया विभक्तिः पतिं पति पतीन्। तृतीया विभक्तिः पत्या पतिभ्यां पतिभिः। चतुर्थी विभक्तिः पत्ये पतिभ्यां पतिभ्यः। पञ्चमी विभक्तिः पत्युः पतिभ्यां पतिभ्यः। षष्ठी विभक्तिः पत्युः पत्योः पतीनाम्। सप्तमी विभक्तिः पत्यौ पत्योः पतिषु। संबोधनप्रथमा हे पते हे पति हे पतयः। इकारान्तः पुल्लिङ्गः सखिशब्दः प्रथमा विभक्तिः सखा सखायौ सखायः। द्वितीया विभक्तिः सखायं सखायौ सखीन्। तृतीया विभक्तिः सख्या सखिभ्यां सखिभिः। चतुर्थी विभक्तिः सख्ये सखिभ्यां सखिभ्यः। पञ्चमी विभक्तिः सख्युः सखिभ्यां सखिभ्यः। षष्ठी विभक्तिः सख्युः सख्योः सखीनाम्। सप्तमी विभक्तिः सख्यौ सख्योः सखिषु। संबोधनप्रथमा हे सखे हे सखायौ हे सखायः। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवं उपास्महे।